శుభకార్యాలకు పూజార్ల కోసం వెతుకుతున్నారా? ఇక నుండి అవసరం లేదు. పూజారీస్.com లో అతి తక్కువ ధరలకే పూజార్లను ముందే బుక్ చేసుకోండి. వెంటనే కాల్ చేయండి. श्रीजानिरत्रितनया पतिरब्जगर्भ सर्वे च दैवतगणाः समहर्षयोमि एते भूतनिचयाः समुदीरयन्ति गायत्री लोकविनुते तव सुप्रभातम् पुष्पोच्चय प्रविलसत्करकञ्जयुग्मा गङ्गादिदिव्यतटिनीवरतीरदेशे श्वर्घ्यं समर्पयितु मन्त्रजनास्तवैते गायत्री लोकविनुते तव सुप्रभातम् कर्णेऽमृतं विकिरता स्वरसञ्चयेन सर्वे द्विजा श्रुतिगणं समुदीरयन्ति पस्याश्रमासध वृक्षतलेषु देवी गायत्री लोकविनुते तव सुप्रभातम् गावो महर्षिनिचयाश्रमभूमिभागात् गन्तुं वनाय सनकैः प्रयान्ति वत्सान् पयोमृतरसं ननु पायुयित्या गायत्री लोकविनुते तव सुप्रभातम् शिष्यप्रबोधनपरावरमौनिमुख्याः व्याख्यान्ति वेदगदितं स्फुटधर्मतत्त्वतम् स्वीयाश्रमाङ्गणतलेषु मनोहरेषु गायत्री लोकविनुते तव सुप्रभातम् श्रोत्रामृतं श्रुतिरवं कलयन्त एते विस्मृत्य गन्तुमटवीं फललाभलोभात् वृक्षाग्रभूमिषु वनेषु लसन्ति कीराः गायत्री लोकविनुते तव सुप्रभातम् मूर्तित्रयात्मकलिते निगमत्रयेण वेद्ये स्वरत्रय परिस्फुटमन्तरूपे तत्त्वप्रबोधन परोपनिषत्प्रपञ्चे गायत्री लोकविनुते तव सुप्रभातम् विश्वात्मिके निगमशीर्षवतं स्वरूपे सर्वागमान्तरुदिते वरतैजसात्मन् प्राज्ञात्मिके सृजनपोषण संहृतिस्थे गायत्री लोकविनुते तव सुप्रभातम् तुर्यात्मिके सकलतत्त्वगणानतीते आनन्दभोगकलिते परमार्थदत्री ब्रह्मानुभूतिवरदे सततं जनानां गायत्री लोकविनुते तव सुप्रभातम् तारस्वरेण मधुरं परिगीयमाने मन्द्रस्वरेण मधुरेण च मध्यमेन गानात्मिके निखिललोक मनोज्ञभावे गायत्री लोकविनुते तव सुप्रभातम् पापाटवीदहन जागृतमानसात्वं भक्तौघपालन निरन्तर दीक्षितासि त्वय्येव विश्वमखिलं स्थिरतामुपैति गायत्री लोकविनुते तव सुप्रभातम् या वैदिकी निखिल पावन पावनी
प्रपञ्चं सकलभूमिरुहाग्रदेशे श्वाधाय तत्कृतपरोपकृतो प्रसन्नः भानुः करोत्यवसरे कनकाभिषेकम् गायत्री लोकविनुते तव सुप्रभातम् दिव्यापगासु सरसीषु वने निकुञ्जे शुच्छावचानि कुसुमानि मनोहराणि पुल्लानि सन्ति परितस्तव पूजनाय गायत्री लोकविनुते तव सुप्रभातम् कुर्वन्ति पक्षिनिचयाः कलगानमेते वृक्षाग्रमुन्नततरासनमाश्रयन्तः देवी त्वदीयमहिमानमुदीरयन्तो गायत्री लोकविनुते तव सुप्रभातम् विश्वेसि विष्णुभगिनि श्रुतिवाक्स्वरूपे तन्मातृके निखिलमन्तमयस्वरूपे गानात्मिके निखिलतत्त्वनिजस्वरूपे गायत्री लोकविनुते तव सुप्रभातम् तेजोमयि त्रिभुवनावनसक्तचित्ते सन्ध्यात्मिके सकलकालकलास्वरूपे मृत्युञ्जये जयिनि नित्यनिरन्तरात्मन् गायत्री लोकविनुते तव सुप्रभातम् त्वामेव देवि परितो निखिलानि तन्त्राण्याभाति तत्त्वमखिलं भवतीं विवृण्वत् त्वं सर्वदासि तरुणारुणदिव्यदेहे गायत्री लोकविनुते तव सुप्रभातम् नित्यासि देवि भवती निखिले प्रपञ्चे वन्द्यासि सर्वभुवनैः सततोद्यतासि धीप्रेरिकासि भुवनस्य चराचरस्य गायत्री लोकविनुते तव सुप्रभातम् वन्दामहे भगवतीं भवतीं भवाब्धी सन्तारिणीं त्रिकरणैः करुणामृताब्धे सम्पस्य चिन्मयतनो करुणार्द्रदृष्ट्या गायत्री लोकविनुते तव सुप्रभातम् त्वं मातृकामयतनुः परमप्रभावा त्वय्येव देवि परमः पुरुषः पुराणः त्वत्तः समस्तभुवनानि समुल्लसन्ति गायत्री लोकविनुते तव सुप्रभातम् त्वं वै प्रसूर्निखिलदेवगणस्य देवी त्वं स्तूयसे त्रिशवणं निखिलैश्च लोकैः त्वं देशकालपरमार्थपरिस्फुटासि गायत्री लोकविनुते तव सुप्रभातम् त्वं गाधिसूनु परमर्षिवरेण दृष्टा तेजोमयी सवितुरात्ममयाखिलार्था सर्वार्थधा प्रणतभक्तजनस्य सस्वत् गायत्री लोकविनुते तव सुप्रभातम् सङ्कल्प्य लोकमखिलं मनसैव सोषे कारुण्यभावकलितावसि लोकमाता कोपान्विता
श्वेतप्रभैर्भुवनरक्षण बुद्धिदीक्षैः वक्त्रैर्युते निगममातरुदारसत्त्वे गायत्री लोकविनुते तव सुप्रभातम् कारुण्यवीचि निचयामलकान्तिकान्ताम् ब्रह्मादि सर्वदिविजेड्य महाप्रभावाम् प्रीत्या प्रसारय दृशं मयि लोकमातः गायत्री लोकविनुते तव सुप्रभातम् श्रीलक्ष्मणादिगुरुसत्करुणैकलब्ध विद्याविनीतमतियानयमाननेयः संसेवतेऽत्र भवतीं भुवतीं वचोभिः गायत्री लोकविनुते तव सुप्रभातम् गायत्री लोकविनुते तव सुप्रभातम् गायत्री लोकविनुते तव सुप्रभातम् श्रीजानिरत्रितनया पतिरब्जगर्भ सर्वे च दैवतगणाः समहर्षयोमि एते भूतनिचयाः समुदीरयन्ति गायत्री लोकविनुते तव सुप्रभातम् पुष्पोच्चयप्रविलसत्करकञ्जयुग्मा गङ्गादिदिव्यतटिनीवरतीरदेशे श्वर्घ्यं समर्पयितु मन्त्रजनास्तवैते गायत्री लोकविनुते तव सुप्रभातम् कर्णेऽमृतं विकिरता स्वरसञ्चयेन सर्वे द्विजा श्रुतिगणं समुदीरयन्ति पस्याश्रमासध वृक्षतलेषु देवी गायत्री लोकविनुते तव सुप्रभातम् गावो महर्षि निचयाश्रमभूमिभागात् गन्तुं वनाय सनकैः सनकैः प्रयान्ति वत्सान् पयोमृतरसं ननु पायुयित्या गायत्री लोकविनुते तव सुप्रभातम् शिष्यप्रबोधनपरावरमौनिमुख्याः व्याख्यान्ति वेदगदितं स्फुटधर्मतत्त्वतम् स्वीयाश्रमाङ्गणतलेषु मनोहरेषु गायत्री लोकविनुते तव सुप्रभातम् श्रोत्रामृतं श्रुतिरवं कलयन्त एते विस्मृत्य गन्तुमटवीं फललाभलोभात् वृक्षाग्रभूमिषु वनेषु लसन्ति कीराः गायत्री लोकविनुते तव सुप्रभातम् मूर्तित्रयात्मकलिते निगमत्रयेण वेद्ये स्वरत्रय परिस्फुटमन्तरूपे तत्त्वप्रबोधन परोपनिषत्प्रपञ्चे गायत्री लोकविनुते तव सुप्रभातम् विश्वात्मिके निगमशीर्षवतं स्वरूपे सर्वागमान्तरुदिते वरतैजसात्मन् प्राज्ञात्मिके सृजनपोषण
तुर्यात्मिके सकलतत्त्वगणानतीते आनन्दभोगकलिते परमार्थदत्री ब्रह्मानुभूतिवरदे सततं जनानां गायत्री लोकविनुते तव सुप्रभातम् तारस्वरेण मधुरं परिगीयमाने मन्द्रस्वरेण मधुरेण च मध्यमेन गानात्मिके निखिललोक मनोज्ञभावे गायत्री लोकविनुते तव सुप्रभातम् पापाटवीदहन जागृतमानसात्वं भक्तौघपालन निरन्तर दीक्षितासि त्वय्येव विश्वमखिलं स्थिरतामुपैति गायत्री लोकविनुते तव सुप्रभातम् या वैदिकी निखिल पावन पावनी वाक् या लौकिकी व्यवहृति प्रवणा जनानां या काव्यरूपकलिता तव रूपमेताः गायत्री लोकविनुते तव सुप्रभातम् दिव्यं विमानमधिरुह्य नभोऽङ्गणेत्र गायन्ति दिव्यमहिमानमिमे भवत्याः पश्य प्रसीद निचया दिविजाङ्गनानां गायत्री लोकविनुते तव सुप्रभातम् हैमीं रुचं सकलभूमिरुहाग्रदेशे श्वाधाय तत्कृतपरोपकृतो प्रसन्नः भानुः करोत्यवसरे कनकाभिषेकम् गायत्री लोकविनुते तव सुप्रभातम् दिव्यापगासु सरसीषु वने निकुञ्जे शुच्छावचानि कुसुमानि मनोहराणि पुल्लानि सन्ति परितस्तव पूजनाय गायत्री लोकविनुते तव सुप्रभातम् कुर्वन्ति पक्षिनिचयाः कलगानमेते वृक्षाग्रमुन्नततरासनमाश्रयन्तः देवी त्वदीयमहिमानमुदीरयन्तो गायत्री लोकविनुते तव सुप्रभातम् विश्वेसि विष्णुभगिनि श्रुतिवाक्स्वरूपे तन्मातृके निखिलमन्तमयस्वरूपे गानात्मिके निखिलतत्त्वनिजस्वरूपे गायत्री लोकविनुते तव सुप्रभातम् तेजोमयि त्रिभुवनावनसक्तचित्ते सन्ध्यात्मिके सकलकालकलास्वरूपे मृत्युञ्जये जयिनि नित्यनिरन्तरात्मन् गायत्री लोकविनुते तव सुप्रभातम् त्वामेव देवि परितो निखिलानि तन्त्राण्याभाति तत्त्वमखिलं भवतीं विवृण्वत् त्वं सर्वदासि तरुणारुणदिव्यदेहे गायत्री लोकविनुते तव सुप्रभातम् नित्यासि देवि भवती निखिले प्रपञ्चे वन्द्यासि सर्वभुवनैः सततोद्यतासि धीप्रेरिकासि भुवनस्य
चराचरस्य गायत्री लोकविनुते तव सुप्रभातम् वन्दामहे भगवतीं भवतीं भवाब्धि सन्तारिणीं त्रिकरणैः करुणामृताब्धे सम्पस्य चिन्मयतनो करुणार्द्रदृष्ट्या गायत्री लोकविनुते तव सुप्रभातम् त्वं मातृकामयतनुः परमप्रभावा त्वय्येव देवि परमः पुरुषः पुराणः त्वत्तः समस्तभुवनानि समुल्लसन्ति गायत्री लोकविनुते तव सुप्रभातम् त्वं वै प्रसूर्निखिलदेवगणस्य देवी त्वं स्तूयसे त्रिशवणं निखिलैश्च लोकैः त्वं देशकालपरमार्थपरिस्फुटासि गायत्री लोकविनुते तव सुप्रभातम् त्वं गाधिसूनु परमर्षिवरेण दृष्टा तेजोमयी सवितुरात्ममयाखिलार्था सर्वार्थधा प्रणतभक्तजनस्य सस्वत् गायत्री लोकविनुते तव सुप्रभातम् सङ्कल्प्य लोकमखिलं मनसैव सोषे कारुण्यभावकलितावसि लोकमाता कोपान्विता तमखिलं कुरुषे प्रलीनं गायत्री लोकविनुते तव सुप्रभातम् मुक्ता भवितृमसुवर्णमहेन्द्रनील श्वेतप्रभैर्भुवनरक्षण बुद्धिदीक्षैः वक्त्रैर्युते निगममातरुदारसत्त्वे गायत्री लोकविनुते तव सुप्रभातम् कारुण्यवीचि निचयामलकान्तिकान्ताम् ब्रह्मादि सर्वदिविजेड्य महाप्रभावाम् प्रीत्या प्रसारय दृशं मयि लोकमातः गायत्री लोकविनुते तव सुप्रभातम् श्रीलक्ष्मणादिगुरुसत्करुणैकलब्ध विद्याविनीतमतियानयमाननेयः संसेवतेऽत्र भवतीं भुवतीं वचोभिः गायत्री लोकविनुते तव सुप्रभातम् गायत्री लोकविनुते तव सुप्रभातम् गायत्री लोकविनुते तव सुप्रभातम् श्रीजानिरत्रितनया पतिरब्जगर्भ सर्वे च दैवतगणाः समहर्षयोमि एते भूतनिचयाः समुदीरयन्ति गायत्री लोकविनुते तव सुप्रभातम् पुष्पोच्चयप्रविलसत्करकञ्जयुग्माम् गङ्गादिदिव्यतटिनीवरतीरदेशे श्वर्घ्यं समर्पयितु मन्त्रजनास्तवैते गायत्री लोकविनुते तव सुप्रभातम् कर्णे
श्रुतिगणं समुदीरयन्ती पस्याश्रमासध वृक्षतलेषु देवी गायत्री लोकविनुते तव सुप्रभातम् गावो महर्षि निचयाश्रमभूमिभागात् गन्तुं वनाय सनकैः सनकैः प्रयान्ति वत्सान् पयोमृतरसं ननु पायुयित्या गायत्री लोकविनुते तव सुप्रभातम् शिष्यप्रबोधनपरावरमौनिमुख्याः व्याख्यान्ति वेदगदितं स्फुटधर्मतत्त्वतम् स्वीयाश्रमाङ्गणतलेषु मनोहरेषु गायत्री लोकविनुते तव सुप्रभातम् श्रोत्रामृतं श्रुतिरवं कलयन्त ये ते विस्मृत्य गन्तुमटवीं फललाभलोभात् वृक्षाग्रभूमिषु वनेषु लसन्ति कीराः गायत्री लोकविनुते तव सुप्रभातम् मूर्तित्रयात्मकलिते निगमत्रयेण वेद्ये स्वरत्रय परिस्फुटमन्तरूपे तत्त्वप्रबोधन परोपनिषत्प्रपञ्चे गायत्री लोकविनुते तव सुप्रभातम् विश्वात्मिके निगमशीर्षवतं स्वरूपे सर्वागमान्तरुदिते वरतैजसात्मन् प्राज्ञात्मिके सृजनपोषण संहृतिस्थे गायत्री लोकविनुते तव सुप्रभातम् तुर्यात्मिके सकलतत्त्वगणानतीते आनन्दभोगकलिते परमार्थदत्री ब्रह्मानुभूतिवरदे सततं जनानां गायत्री लोकविनुते तव सुप्रभातम् तारस्वरेण मधुरं परिगीयमाने मन्द्रस्वरेण मधुरेण च मध्यमेन गानात्मिके निखिललोक मनोज्ञभावे गायत्री लोकविनुते तव सुप्रभातम् पापाटवीदहन जागृतमानसात्वं भक्तौघपालन निरन्तर दीक्षितासि त्वय्येव विश्वमखिलं स्थिरतामुपैति गायत्री लोकविनुते तव सुप्रभातम् या वैदिकी निखिल पावन पावनी वाक् या लौकिकी व्यवहृति प्रवणा जनानां या काव्यरूपकलिता तव रूपमेताः गायत्री लोकविनुते तव सुप्रभातम् दिव्यं विमानमधिरुह्य नभोऽङ्गणेत्र गायन्ति दिव्यमहिमानमिमे भवत्याः पश्य प्रसीद निचयादिविजाङ्गनानां गायत्री लोकविनुते तव सुप्रभातम् हैमीं रुचं सकलभूमिरुहाग्रदेशे श्वाधाय तत्कृतपरोपकृतो प्रसन्नः भानुः करोत्यवसरे कनकाभिषेकम् गायत्री लोकविनुते तव सुप्रभातम्
वनेषु वने निकुञ्जे शुच्छावचानि कुसुमानि मनोहराणि पुल्लानि सन्ति परितस्तव पूजनाय गायत्री लोकविनुते तव सुप्रभातम् कुर्वन्ति पक्षिनिचयाः कलगानमेते वृक्षाग्रमुन्नततरासनमाश्रयन्तः देवी त्वदीयमहिमानमुदीरयन्तो गायत्री लोकविनुते तव सुप्रभातम् विश्वेसि विष्णुभगिनि श्रुतिवाक्स्वरूपे तन्मातृके निखिलमन्तमयस्वरूपे गानात्मिके निखिलतत्त्वनिजस्वरूपे गायत्री लोकविनुते तव सुप्रभातम् तेजोमयि त्रिभुवनावनसक्तचित्ते सन्ध्यात्मिके सकलकालकलास्वरूपे मृत्युञ्जये जयिनि नित्यनिरन्तरात्मन् गायत्री लोकविनुते तव सुप्रभातम् त्वामेव देवि परितो निखिलानि तन्त्राण्याभाति तत्त्वमखिलं भवतीं विवृण्वत् त्वं सर्वदासि तरुणारुणदिव्यदेहे गायत्री लोकविनुते तव सुप्रभातम् नित्यासि देवि भवती निखिले प्रपञ्चे वन्द्यासि सर्वभुवनैः सततोद्यतासि धीप्रेरिकासि भुवनस्य चराचरस्य गायत्री लोकविनुते तव सुप्रभातम् वन्दामहे भगवतीं भवतीं भवाब्धि सन्तारिणीं त्रिकरणैः करुणामृताब्धे सम्पस्य चिन्मयतनो करुणार्द्रदृष्ट्या गायत्री लोकविनुते तव सुप्रभातम् त्वं मातृकामयतनुः परमप्रभावा त्वय्येव देवि परमः पुरुषः पुराणः त्वत्तः समस्तभुवनानि समुल्लसन्ति गायत्री लोकविनुते तव सुप्रभातम् त्वं वै प्रसूर्निखिलदेवगणस्य देवी त्वं स्तूयसे त्रिशवणं निखिलैश्च लोकैः त्वं देशकालपरमार्थपरिस्फुटासि गायत्री लोकविनुते तव सुप्रभातम् त्वं गाधिसूनु परमर्षिवरेण दृष्टा तेजोमयी सवितुरात्ममयाखिलार्था सर्वार्थधा प्रणतभक्तजनस्य सस्वत् गायत्री लोकविनुते तव सुप्रभातम् सङ्कल्प्य लोकमखिलं मनसैव सोषे कारुण्यभावकलितावसि लोकमाता कोपान्विता तमखिलं कुरुषे प्रलीनं गायत्री लोकविनुते तव सुप्रभातम् मुक्ता भवित्रुमसुवर्णमहेन्द्रनील श्वेतप्रभैर्भुवनरक्षण बुद्धिदीक्षैः वक्त्रैर्युते निगममातरुद
सुप्रभातम्